स्वात्मानं राजसुदिनत्वं सुदिनत्वं सुदिनत्वं अन्नायजनते महते सौभागाय सौभागाय सत्यं सत्यं देशाभ्यां देशाभ्यां महिमानं महिमानाम् इन्द्रियम् इंद्रियमिति इंद्रियम् अस्मांसु स्विन्द्रावरुण इंद्रावरुण घृतश्च्युतः घृतश्च्युतस्त्रिभिः घृतश्च्युतरिते घृतश्च्युतः स्त्रिभिः स्वात्तेभिः त्रिभिरिति त्रिभिः स्वात्तेभिरवतम् अवतं शुभः शुभत्पति पति इति पति एष विश्वविदु विश्ववित् पवते पवते मनीषी मनीषी सोमाः सोमो विश्वस्य विश्वस्य भुवनस्य भुवनस्य राजा राजेति राजा द्रप्साङ्गे ये रजन् विदधेषु विदधेष्विन्दोः इन्दुर्वि विवारं वारमव्यं अव्यं समया समयाति अतियाति यातीति याति ओम स्वस्ति विनय ओम अनाधृष्टावरस्तादग्नेराधेपत्य आयुर्मेदाः पुत्रवादे दक्षिणदगिन्द्रस्याधे पत्ये प्रजां मेदाः सुषदा पश्चाद्देवस्यास विदुराधे पत्ये चक्षुर्मेधा आश्रोतिरुत्तरतो धातुराधे पत्ये राजस्पोषं मेदाः विधृतिरुपरिष्टाद्रहस्पतेराधे पत्योजो मेधा विश्वाभ्योमानाष्ट्राभ्यस्पाहि मनोरश्वासे कश्यपस्यत्रियायुषञ्जपदग्ने स्त्रियायुषं यद्देवानान्द्रियायुषं तन्मे अस्तु त्रियायुषं येन धाता बृहस्पतिरिन्द्रस्य जायुषे पावतु तेन देववामि ब्रह्माणा जीवाता वे जीवानाय दीर्घायुत्वाय बलाय वर्चसे सुप्रजास्त्वाय जासा अथो जीव शरदः शतम् ओम भवजत भानाज संजोः अग्निस्त्रेडित्रिधातोऽन्याक्षेद विदथा गभिः सत्रे घोरे गादशागो इहा यक्षच्च विप्रजच्छदा विप्रोधोतः परिष्कृतः न बन्धा बन्धके सभे इंद्राविष्टो दृगम्भताश्चम्बरस्थलवपुरो नवदिन्दष्टधिष्टल् शतं वर्चनः सहस्रं ददाकगो अथो प्रत्युदरस्य वीरान् उत भाताभिः च मन्वभेन दभेत्वा जहति पुत्रदेवाः अथ ब्रवीत् पुत्रमिन्द्रो हरिश्चल् सखे विष्णो वितरं विक्रमस्व रोचनो रोचमानः शोभनः शोभमानः कल्याणः प्रतिभागन्नादे निमः प्राते भागान्नाद हिं धीमः ओ आयुर्विश्वं विश्वमायुरसे मयि प्राजान्दाशाराधीनिधे यस्मै शातञ्जीवे मदातो वयन्ते नचिक्रदत्स्वपाय भूवदग्ने व्याजस्वरो दासे उरुचे युञ्जन्तुत्वा मरुतो विश्ववेदसामन्नाय नवासारातहौयम् दूरे चित्सन्दामरुषास इन्द्रमाच्या वयन्तु सख्याय विप्रम् यद्गायत्रीं बृहते मर्कमस्मै सौत्रामन्यादधूषन्त देवाः अद्भुत्वा राजा वरुणोऽह्वयत सोमस्त्वाह्वयत पर्वतेभ्यः इन्द्रस्त्वाह्वयत विद्याभ्यश्चेन भूत्वा विषा